अथ द्वाविंशोऽध्यायः राजोवाच यदेतद्भगवत आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशीनामभिमुखं प्रचलितं चाप्रदक्षिणं भगवतो पवर्णितममुष्य वयं कथमनुमिमीमहीति सहोवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेष्वप्युपलभ्यमानत्वादेवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिरन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलभ्यमानत्वात् स एष भगवानादिपुरुष एव साक्षान्नारायणो लोकानां स्वस्तस्य आत्मानं तृतीयतृतीमयं त्रयीमयं कर्मविशुद्धिनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्ताधिश्रुतुषु यतोपजोषमृतुगुणान् विदधाति तमेतमिह पुरुषास्त्रय्या विद्यया वर्णाश्रमाचाराणुपथा उच्चावचैकर्मभिराम्नाथैर्योगवितानिश्च श्रद्धया यजन्तोऽञ्जसाश्रेय समधिगच्छन्ति अतः स एष आत्मा लोकानां द्यावा पृथिव्योरन्तरेण नभो वलयस्य कालचक्रगतो द्वादश मासान् भुङ्क्ते राशिसंज्ञां संवत्सरावय वान्मासपक्षद्वयं दिवानक्तं चेति सपादर्क्षद्वयमुपदिशन्ति यावता षष्टमं शम्भुञ्जेत स वै ऋतुरित्युपदिश्यते संवत्सरावयवः अथ च यावतार्धेन नभो वित्यां प्रचरति तं कालमयनमाचक्षते अथ च यावन्नभो मण्डलं सह द्यावा पृथिव्योर्मण्डलाभ्यां कार्त्येन सह भुञ्जेत तं कालं संवत्सरम् परिवत्सरमेडावत्सरमणुवत्सरं वत्सरमिति भानोर्मान्द्यशैग्र्य समगतिभिः समामनन्ति एवं चन्द्रमा अर्कघभस्तिभ्य उपरिष्टाल्लक्षयोजनत उपलभ्यमानोऽर्कस्य संवत्सरभुक् तिं पक्षाभ्यां मासभुक्तिं सपादर्क्षाभ्यां दिनेनैव पक्षभुक्तिमग्रचारी द्रुततरगमनो भुङ्क्ते अत चापूर्यमाणाभिश्चक्कलाभिरमराणां क्षीयमाणाभिश्चक्कलाभिपित्रोणामहोरात्राणि
पूर्वपक्षापरपक्षाभ्यां वितन्वान सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशदामूर्तेर्भुङ्क्ते य एष षोडश खल पुरुषो भगवान् मनोमयोन्नमयो मृतमयो देवपितृमनुष्य भूतपशुपक्षी सरीसृपविरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति तत उपरिष्टात् त्रिलक्षयो जनतो नक्षत्राणि मेरुं दक्षिणेनैव कालायनयेश्वरयोजितानि सहाभिजिताष्टाविंशतिः तत उपरिष्टादुषणाद्विलक्षयो जनत उपलभ्यते पुरत पश्चात् सहैव वार्कस्य शैग्र्यमान्द्यसाम्याभिर्गतिभिरर्कवच्छरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयंश्चारेणाणु मीयते सवृष्टिविष्टं भग्रहोपशमनः उशनसा बुधो व्याख्यातस्तत उपरिष्टाद्विलक्षयो जनतो बुध सोमसुत उपलभ्यमान प्रायेण शुभकृद्यदार्काद्व्यतिरिच्येत तदातिवाताभ्रप्रयाणावृष्ट्यादि भयमाशंसते अथ ऊर्ध्वमङ्गारकोऽपि योजनलक्षद्वितय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षैरेकैकशो राशेन्द्वादशाणु भुङ्क्ते यदि न वक्रेणाभिवर्तते प्रायेणाशुभग्रहो घशंसः तत उपरिष्टाद्विलक्षयो जनान्तरगतो भगवान् बृहस्पतिरेकैकस्मिन् राशौ परिवत्सरं चरति यदि न वक्रस्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य तत उपरिष्टाद्योजनलक्षद्भ्यात् प्रतीयमाणः शनैश्चर एकैकस्मिन् राशौ त्रिंशन्मासान् विलम्बमाण सर्वाणेवाणुपर्येति तावद्भिरणुवत्सरे प्रायेण हि सर्वेषामशान्तिकरः तत उत्तरस्माद्धृषय एकादशलक्षयोजनान्तर उपलभ्यन्ते य एव लोकानां शमनुभावयन्तो भगवतो विष्णोर्यत्परमं पदं प्रदक्षिणं प्रक्रमन्ति एते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ज्योतिश्चक्रवर्णने द्वाविंशोऽध्यायः